चाहता हूं दुआओं त्रयः चत्वारः पञ्च षड् सप्त बोलो जल्दी अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टदश नवदश विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयोत्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षड्त्रिंशत् सप्तत्रिंशत् अष्टत्रिंशत् नवत्रिंशत् चत्वारिंशत् एकचत्वारिंशत् द्वौचत्वारिंशत् त्रयोचत्वारिंशत् चतुर्चत्वारिंशत् पञ्चचत्वारिंशत् षड्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत् एकपञ्चाशत् द्वौ पञ्चाशत् त्रयोपञ्चाशत् चतुर्पञ्चाशत् पञ्चपञ्चाशत् षड्पञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् षष्टिः एकषष्टिः द्वौषष्टिः त्रयोषष्टिः चतुर्षष्टिः पञ्चषष्टिः षड्षष्टिः सप्तषष्टिः अष्टषष्टिः नवषष्टिः सप्ततिः एकसप्ततिः द्वौसप्ततिः त्रयोसप्ततिः चतुर्सप्ततिः पञ्चसप्ततिः षड्सप्ततिः सप्तसप्ततिः अष्टसप्ततिः नवसप्ततिः अशीतिः एकाशीतिः द्वाशीतिः त्रयोशीतिः चतुरशीतिः पञ्चाशीतिः षडाशीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः नवतिः एकनवतिः द्वौनवतिः त्रयोनवतिः चतुर्नवतिः पञ्चनवतिः षड्नवतिः सप्तनवतिः अष्टनवतिः नवनवतिः शतम्